अस्य श्री गोपाल सहस्रनाम स्तोत्र मंत्रस्य श्री नारद ऋषिः अनुष्ठुप छन्दः श्री गोपालो देवता कामो बीजं माया शक्तिः चंद्रः कीलकम् श्री कृष्ण चंद्र भक्ति रूप फल प्राप्त्यये श्री गोपाल सहस्रनाम जपे विनियोगः। ओम ऐं क्लीं बीजं श्रीं ह्रीं शक्तिः श्री वृंदावन निवासः कीलकं श्री राधा प्रियं परम ब्रह्मेति मंत्रः धर्मादि चतुर्विध पुरुषार्थ सिद्ध्यर्थे जपे विनियोगः। कस्तूरी तिलकं ललाट पटले वक्षस्थले कौस्तुभं नासाग्रे वरमौक्तिकं करतले वेणुः करे कंकणं सर्वांगे हरिचंदनं सुललितं कंठे च मुक्तावली गोपाश्री परिवेष्टितो विजयते गोपाल चूड़ामणि फुल्लेन्दीवर कान्तिमिन्दुवदनौ बर्हावतं प्रियं श्रीवत्साङ्कमुदार कौस्तुभधरं पीताम्बरं सुन्दरं गोपीनां नयनोत्पलार्चिततनु गोगोपसंघाभृतं गोविन्दं कलवेणुवादनपरं दिव्याङ्गभूषं भजे। ओम क्लीं देवः कामदेवः कामबीजशिरोमणिः श्रीगोपालो महीपालः सर्ववेदाङ्गपारगः। ॐ क्लीं देवः कामदेवः कामबीजशिरोमणिः श्रीगोपालो महीपालः सर्ववेदाङ्गपारगः। धरणीपालको धन्यः पुण्डरीकः सनातनः गोपतिर्भूपतिः शास्ता प्रहर्ता विश्वतोमुखः। धरणीपालको धन्यः पुण्डरीकः सनातनः गोपतिः भूपतिः शास्ता प्रहर्ता विश्वतोमुखः। आदिकर्ता महाकर्ता महाकालः प्रतापवान् जगज्जीवो जगद्धाता जगद्भर्ता जगद्वसुः। आदिकर्ता महाकर्ता महाकालः प्रतापवान् जगज्जीवो जगद्धाता जगद्भर्ता जगद्वसुः। मत्स्यो भीमः कुहुर्भर्ता हर्ता वाराहमूर्तिमान् नारायणो ऋषिकेशो गोविन्दो गरुडध्वजः। मत्स्यो भीमः कुहुर्भर्ता हर्ता वाराहमूर्तिमान् नारायणो ऋषिकेशो गोविन्दो गरुडध्वजः। गोकुलेन्द्रो महाचन्द्रः शर्वरी प्रियकारकः कमलामुमलोलाक्षः पुण्डरीकशुभावः। गोकुलेन्द्रो महाचन्द्रः शर्वरी प्रियकारकः कमलामुखलोलाक्षः पुण्डरीकशुभावः। दुर्वासाः कपिलो भौमः सिन्धुसागर संगमः गोविन्दो गोपतिर्गोत्रः कालिन्दी प्रेम पूरकः। दुर्वासा कपिलो भौमः सिन्धुसागर संगमः गोविन्दो गोपतिर्गोत्रः कालिन्दी प्रेम पूरकः। गोपस्वामी गोकुलेन्द्रो गोवर्धन वरप्रदः नन्दादि गोकुलत्राता दाता दारिद्र्य भंजन। गोपस्वामी गोकुलेन्द्रो गोवर्धन वरप्रदः
नन्दादि गोकुलत्राता दाता दारिद्र्यभञ्जनः सर्वमङ्गलदाता च सर्वकामप्रदायकः आदिकर्ता महीभर्ता सर्वसागरसिन्धुजः सर्वमङ्गलदाता च सर्वकामप्रदायकः आदिकर्ता महीभर्ता सर्वसागरसिन्धुजः गजगामी गजोद्धारी कामी कामकलानिधिः कलङ्करहितश्चन्द्रो बिम्बास्यो बिम्बसत्तमः गजगामी गजोद्धारी कामी कामकलानिधिः कलङ्करहितश्चन्द्रो बिम्बास्यो बिम्बसत्तमः मालाकारः कृपाकारः कोकिलास्वरभूषणः रामो नीलाम्बरो देवो हलिदुर्गममर्दनः मालाकारः कृपाकारः कोकिलास्वरभूषणः रामो नीलाम्बरो देवो हलिदुर्गममर्दनः सहस्राक्षपुरीभेत्ता महामारी विनाशनः शिवः शिवतमो भेत्ता बलाराति प्रपूजकः सहस्राक्षपुरी भेत्ता महामारी विनाशनः शिवः शिवतमो भेत्ता बलाराति प्रपूजकः कुमारी वरदायी च वरेण्यो मीनकेतनः नरो नारायणो धीरो राधापतिरुदारधीः कुमारी वरदायी च वरेण्यो मीनकेतनः नरो नारायणो धीरो राधापतिरुदारधीः श्रीपतिः श्रीनिधिः श्रीमान् मापतिः प्रतिराजः वृन्दापतिः कुलग्रामी धामी ब्रह्म सनातनः श्रीपति श्रीनिधि श्रीमान् मापतिः प्रपिराजः वृन्दापति कुलग्रामी धामी ब्रह्म सनातनः रेवती रमणो रामश्चञ्चलश्चारुलोचनः रामायण शरीरोऽयं रामी रामः श्रियः प्रीतिः रेवती रमणो रामश्चञ्चलश्चारुलोचनः रामायण शरीरोऽयं रामी रामः श्रियापतिः शर्वरः शर्वरी शर्वः सर्वत्र शुभदायकः राधा राधैत्यो राधि राधा चित्त प्रमोदकः शर्वरः शर्वरी शर्वः सर्वत्र शुभदायकः राधा राधयितो राधि राधा चित्त प्रमोदकः राधारति सुखोपेतो राधा मोहन तत्परः राधा वशीकरो राधा हृदयाम्भोज षट्पदः राधारति सुखोपेतो राधा मोहन तत्परः राधा वशीकरो राधा हृदयाम्भोज षट्पदः राधा लिंगन सम्मोहो राधा नर्तन कौतुकः राधा संजात संप्रीति राधा काम फलप्रदः राधा लिंगन सम्मोहो राधा नर्तन कौतुकः राधा संजात संप्रीति राधा काम फलप्रदः वृंदापतिः कोशनिधिः कोकशोक विनाशकः चंद्रापतिश्च चंद्रपतिश्चंडकोदंडभंजनः वृंदापतिः कोशनिधिः कोकशोक विनाशकः चंद्रापतिश्चंद्रपतिश्चंडकोदंडभाजनः रामो दाशरथी रामो भृगुवंश समुद्भवः आत्मा रामो जितक्रोधो मोहो मोहान्धभंजनः रामो दाशरथी रामो भृगुवंश समुद्भवः आत्मा रामो जितक्रोधो मोहो मोहान्धभंजनः वृषभानुर्भवो भावः काश्यपी करुणानिधिः कोलाहलो हलिहाली हेली हलधर प्रियः वृषभानुर्भवो भावः काश्यपी करुणानिधिः कोलाहलो हलिहाली हेली हलधर प्रियः राधा मुखाब्ज मार्तंडो भास्करो रविजो विदुः विधिर्विधाता वरुणो वारुणो वारुणी प्रियः राधा मुखाब्ज मार्तंडो भास्करो रविजो विदुः विधिर्विधाता वरुणो वारुणी प्रियः रोहिणी हृदयानंदी
वसुदेवात्मजो बलि नीलाम्बरो रोहिणेयो जरासन्धवधो मलः रोहिणी हृदयानन्दी वसुदेवात्मजो बलि नीलाम्बरो रोहिणेयो जरासन्धवधो मलः नागो नवाम्भो विरदो वीरः वरदो बलि गोपथो विजयी विद्वान् शिपिविष्टः सनातनः नागो नवाम्भो वरदो वीरः वरदो बलि गोपथो विजयी विद्वान् शिपिष्टः सनातनः परशुराम वचोग्राही वरग्राही श्रृगालः तमघोषोपदिष्टा च रथग्राही सुदर्शनः परशुराम वचोग्राही वरग्राही श्रृगालः दमघोषोपदेष्टा च रथग्राही सुदर्शनः वीरपत्नी यशस्त्राता जरा व्याधि विघातकः द्वारकावास तत्त्वज्ञो हुताशन परप्रदः वीरपत्नी यशस्त्राता जरा व्याधि विघातकः द्वारकावास तत्त्वज्ञो हुताशन परप्रदः यमुना वेग संहारी नीलाम्बरधरः प्रभुः विभुः शरासनो धन्वी गणेशो गणनायकः यमुना वेग संहारी नीलाम्बरधर प्रभु विभूषरासनो धन्वी गणेशो गणनायकः लक्ष्मणो लक्षणो लक्ष्यो रक्षो वंश विनाशनः वामनो वामनी भूतो वमनो वमनारुः लक्ष्मणो लक्षणो लक्ष्यो रक्षो वंश विनाशनः वामनो वामनीभूतो वमनो वमनारुः यशोदानन्दनः कर्ता यमलार्जुन मुक्तिदः उलूखली महामानी दामबद्धा व्ययीशमी यशोदानन्दनः कर्ता यमलार्जुन मुक्तिदः उलूकली महामानी दामबद्धा वैशमी भक्तानुकारी भगवान् केशवोच्चलधारकः केशिहा मधुहा मोहि वृषासुर विघातकः भक्तानुकारी भगवान् केशवोच्चलधारकः केशिया मधुहा मोहि वृषासुर विघातकः अघासुर विनाशी च पूतना मोक्षदायकः कुब्जा विनोदी भगवान् कंस मृत्युर्महामखी अघासुर विनाशी च पूतना मोक्षदायकः कुब्जा विनोदी भगवान् कंस मृत्युर्महामखी अश्वमेधो वाजपेयो गोमेधो नरमेधवान् कंदर्पकोटिलावण्यश्च चंद्रकोटि सुशीतलः अश्वमेधो वाजपेयो गोमेधो नरमेधवान् कंदर्पकोटिलावण्यश्चन्द्रकोटि सुशीतलः रविकोटि प्रतीकाशो वायुकोटि महाबलः ब्रह्मा ब्रह्मांडकर्ता च कमला वाञ्छितप्रदः रविकोटि प्रतीकाशो वायुकोटि महाबलः ब्रह्मा ब्रह्माण्डकर्ता च कमला वाञ्छितप्रदः कमला कमलाक्षश्च कमलामुखलोलुपः कमलाव्रतधारी च कमलाभः पुरन्दरः कमला कमलाक्षश्च कमलामुखलोलुपः कमलाव्रतधारी च कमलाभः पुरन्दरः सौभाग्याधिकचित्तोऽयं महामायी महोत्कटः तारकारिः सुरत्राता मारीचक्षोभकारकः सौभाग्याधिकचित्तोऽयं महामायी महोत्कटः तारकारी सुरत्राता मारीचक्षोभकारकः विश्वामित्रप्रियो दान्तो रामो राजीवलोचनः लङ्काधिपकुलध्वंसी विभीषणं वरप्रदः विश्वामित्रप्रियो दान्तो रामो राजीवलोचनः लङ्काधिपकुलध्वंसी विभीषणवरप्रदः सीतानन्दकरो रामो वीरो वारिधिबन्दनः करदूषणसंहारी साकेतपुरवासनः सीतानन्दकरो रामो वीरो वारिधिबन्धनः करदूषणसंहारी साकेतपुरवासनः चन्द्रावलीपतिः कुलः केशी कंसवधोमरः माधवो मधुहा माध्वी
माध्विको माधवो मधुः चन्द्रावलीपतिकूलः केशी कंसवधो मरः माधवो मधुहा माध्वी माध्विको माधवो मधुः मुञ्जाटवी गाहमनो धेनुकारिर्धरात्मजः वंशीवट विहारी च गोवर्धनवनाश्रयः मुञ्जाटवी गाहमनो धेनुकारिर्धरात्मजः वंशीवटविहारी च गोवर्धनवनाश्रयः तथा तालवनोद्देशी भाण्डीरवनशङ्खः तृणावर्त कथाकारी वृषभानुसुतापतिः तथा तालवनोद्देशी भाण्डीरवनशङ्खः तृणावर्त कथाकारी वृषभानुसुतापतिः राधा प्राणसमो राधा वदनाब्ज मधुव्रतः गोपीरञ्जन दैवज्ञो लीला कमल पूजितः राधा प्राण समो राधा मदनाब्ज मधुव्रतः गोपीरञ्जन दैवज्ञो लीला कमल पूजितः क्रीडा कमल संदोहो गोपिका प्रीतिरञ्जनः रञ्जको रञ्जनो रङ्गो रङ्गी रङ्गमहीरुहः क्रीडा कमल संदोहो गोपिका प्रीतिरञ्जनः रञ्जको रञ्जनो रङ्गो रङ्गी रङ्गमहीरुहः कामः कामारि भक्तोऽयं पुराणपुरुषः कविः नारदो देवलो भीमो बालो बालमुखाम्बुजः कामः कामारि भक्तोऽयं पुराणपुरुषः कविः नारदो देवलो भीमो बालो बालमुखाम्बुजः अम्बुजो ब्रह्म साक्षी च योगी दत्तवरो मुनिः ऋषभः पर्वतो ग्रामो नदी पवन वल्लभः अम्बुजो ब्रह्म साक्षी च योगी दत्तवरो मुनिः ऋषभः पर्वतो ग्रामो नदी पवन वल्लभः पद्मनाभः सुरज्येष्ठो ब्रह्मा रुद्रो हि भूषितः गणानां त्राणकर्ता च गणेशो ग्रहिलो ग्रही पद्मनाभः सुरज्येष्ठो ब्रह्मा रुद्रो हि भूषितः गणानां प्राणकर्ता च गणेशो ग्रहिलो ग्रही गणाश्रयो गणाध्यक्षः क्रोडीकृत जगत्त्रयः यादवेन्द्रो द्वारकेन्द्रो मथुरा वल्लभो धुरी गणाश्रयो गणाध्यक्षः क्रोडीकृत जगत्त्रयः यादवेन्द्रो द्वारकेन्द्रो मथुरा वल्लभो धुरी भ्रमरः कुन्तली कुन्ती सुतरक्षी महामखी यमुना वरदाता च काश्यपस्य वरप्रदः भ्रमरः कुन्तली कुन्ती सुतरक्षी महामखी यमुना वरदाता च काश्यपस्य वरप्रदः शङ्खचूडवधोद्दामो गोपीरक्षण तत्परः पाञ्चजन्यकरो रामी त्रिरामी वनजो जयः शङ्खचूडवधोद्दामो गोपी रक्षण तत्परः पाञ्चजन्यकरो रामी त्रिरामी वनजो जयः फाल्गुनः फाल्गुनसखो विराधवदकारकः रुक्मणी प्राणनाथश्च सत्यभामा प्रियङ्करः फाल्गुनः फाल्गुनसखो विराधवदकारकः रुक्मिणी प्राणनाथश्च सत्यभामा प्रियङ्करः कल्पवृक्षो महावृक्षो दानवृक्षो महाफलः अंकुशो भूसुरो भामो भामको भ्रामको हरिः कल्पवृक्षो महावृक्षो दानवृक्षो महाफलः अंकुशो भूसुरो भामो भामको भ्रामको हरिः सरलः शाश्वतो वीरो यदुवंशी शिवात्मकः प्रद्युम्नो बलकर्ता च प्रहर्ता दैत्यः प्रभुः सरलः शाश्वतो वीरो यदुवंशी शिवात्मकः प्रद्युम्नो बलकर्ता च प्रहर्ता दैत्यः प्रभुः महाधनो महावीरो वनमाला विभूषणः तुलसीदाम शोभाढ्यो जालंधर विनाशनः महाधनो महावीरो वनमाला विभूषणः तुलसीदाम शोभाढ्यो जालंधर विनाशनः शूरः सूर्यो मृकण्डश्च भास्करो विश्वपूजितः
रविस्तमोहावन्निश्च वाडवो वडवानलः सूर्यो मृकण्डश्च भास्करो विश्वपूजितः रविस्तमोहावन्निश्च वाडवो वडवानलः दैत्यदर्पविनाशी च गरुडो गरुडाग्रजः गोपीनाथो महीनाथो वृन्दानाथो वरोधकः दैत्यदर्प विनाशी च गरुडो गरुडाग्रजः गोपीनाथो महीनाथो वृन्दानाथो वरोधकः प्रपञ्ची पञ्चरूपश्च लता गुल्मश्च गोपतिः गंगा च यमुना रूपो गोदा वेत्रवती तथा प्रपञ्ची पञ्चरूपश्च लता गुल्मश्च गोपतिः गंगा च यमुना रूपो गोदा वेत्रवती तथा कावेरी नर्मदा तापी गण्डकी सरयुस्तथा राजस्तस्तामसः सत्त्वी सर्वांगी सर्वलोचनः कावेरी नर्मदा तापी गण्डकी सरयुस्तथा राजसस्तामसः सत्त्वी सर्वांगी सर्वलोचनः सुधामयो मृतमयो योगिनी वल्लभः शिवः बुद्धो बुद्धिमतां श्रेष्ठो विष्णुर्जिष्णुः सचीपतिः सुधामयो मृतमयो योगिनी वल्लभः शिवः बुद्धो बुद्धिमतां श्रेष्ठो विष्णुर्जिष्णुः सचीपतिः वंशी वंशधरो लोको विलोको मोहनाशनः रवरावो रवो रावो बालो बालबलाहकः वंशी वंशधरो लोको विलोको मोहनाशनः रवरावो रवो रावो बालो बालबलाहकः शिवो रुद्रो नलो नीलो लाङ्गली लाङ्गलाश्रयः पारदः पावनो हंसो हंसारूढ़ो जगत्पतिः शिवो रुद्रो नलो नीलो लाङ्गली लाङ्गलाश्रयः पारदः पावनो हंसो हंसारूढ़ो जगत्पतिः मोहिनी मोहनो मायी महामायो महामखी वृषो वृषा कपिः कालः काली दमनकारकः मोहिनी मोहनो मायी महामायो महामखी वृषो वृषा कपि कालः काली दमनकारकः कुब्जा भाग्यप्रदो वीरो रजतक्षयकारकः कोमलो वारुणो राजा जलजो जलधारकः कुब्जा भाग्यप्रदो वीरो रजकक्षयकारकः कोमलो वारुणो राजा जलजो जलधारकः हारकः सर्वपापघ्नः परमेष्टि पितामहः खड्गधारी कृपाकारी राधा रमण सुंदरः हारकः सर्वपापघ्नः परमेष्टि पितामहः खड्गधारी कृपाकारी राधा रमण सुंदरः द्वादशारण्य संभोगी शेषनागफणालयः कामः श्यामः सुखः श्रीदः श्रीपतिः श्रीनिधिः कृतिः द्वादशारण्य संभोगी शेषनागफणालयः कामः श्यामः सुखः श्रीदः श्रीपतिः श्रीनिधिः कृतिः हरिर्हरो नरो नारो नरोत्तम ईशु प्रियः गोपाली चित्तहर्ता च करता संसार तारकः हरिर्हरो नरो नारो नरोत्तम ईशु प्रियः गोपाली चित्तहर्ता च करता संसार तारकः आदिदेवो महादेवो गौरी गुरुरनाश्रयः साधुर्मधुर्विधुर्धाता भ्राता क्रूरपरायणः आदिदेवो महादेवो गौरी गुरुरनाश्रयः साधुर्मधुर्विधुर्धाता भ्राता क्रूरपरायणः रोलम्बी च हयग्रीवो वानरारिर्वनाश्रयः वनं वनी वनाध्यक्षो महावन्द्यो महामुनिः रोलम्बी च हयग्रीवो वानरारिर्वनाश्रयः वनं वनी वनाध्यक्षो महावन्द्यो महामुनिः स्यमन्तकमणिप्राज्ञो विज्ञो विघ्नविघातकः
गोवर्धनो वर्धनीयो वर्धनी वर्धन प्रियः स्यमन्तकमणिप्राज्ञो विद्यो विघ्नविघातकः गोवर्धनो वर्धनीयो वर्धनी वर्धनप्रियः वर्धन्यो वर्धनो वर्धि वार्धन्यः सुमुख प्रियः वर्धितो वृद्धको वृद्धो वृन्दारक जनप्रियः वर्धन्यो वर्धनो वर्धि वर्धिन्यः सुमुखप्रियः वर्धितो वृद्धको वृद्धो वृन्दारक जनप्रियः गोपाल रमणी भर्ता सांब कुष्ठ विनाशनः रुक्मिणी हरणः प्रेम प्रेमी चंद्रावली पतिः गोपाल रमणी भर्ता सांब कुष्ठ विनाशनः रुक्मिणी हरण प्रेम प्रेमी चंद्रावली पतिः श्रीकर्ता विश्वभर्ता च नरो नारायणो बली गणो गणपतिश्चैव दत्तात्रेयो महामुनिः श्रीकर्ता विश्वभर्ता च नरो नारायणो बली गणो गणपतिश्चैव दत्तात्रेयो महामुनिः व्यासो नारायणो दिव्यो भव्यो भावुकधारकः स्वः श्रेयसं शिवं भद्रं भावुकं भविकं शुभम् व्यासो नारायणो दिव्यो भव्यो भावुकधारकः स्वश्रेयसं शिवं भद्रं भावुकं भविकं शुभम् शुभात्मकः शुभः शास्ता प्रशास्ता मेघनादः ब्रह्मण्य देवो दीनानाम् उद्धारकर्णक्षमः शुभात्मकः शुभः शास्ता प्रशास्ता मेघनादः ब्रह्मण्य देवो दीनानामुद्धारकर्णक्षमः कृष्णः कमलपत्राक्षः कृष्णः कमललोचनः कृष्णः कामी सदा कृष्णः समस्त प्रियकारकः कृष्णः कमलपत्राक्षः कृष्णः कमललोचनः कृष्णः कामी सदा कृष्णः समस्त प्रियकारकः नंदो नंदी महानंदी मादी मादनकः किली मिली हिली गिली गोली गोला गोला लयो गुली नंदो नंदी महानंदी मादी मादन काकिली मिली हिली गिली गोली गोलो गोला लयो गुली गुग्गुली मारकी शाखी वटः पिप्पलकः कृति म्लेच्छः कालहर्ता च यशोदा यश एव च गुग्गुली मारकी शाखी भटा पिप्पल काकृति म्लेच्छः कालहर्ता च यशोदा यश एव च अच्युतः केशवो विष्णुर्हरिः सत्यो जनार्दनः हंसो नारायणो लीलो नीलो भक्तिपरायणः अच्युतः केशवो विष्णुर् हरि सत्यो जनार्दनः हंसो नारायणो लीलो नीलो भक्तिपरायणः जानकी वल्लभो रामो विरामो विघ्ननाशनः सहस्रांशुर्महाभावुर्वीरबाहुर्महोदधिः जानकी वल्लभो रामो विरामो विघ्ननाशनः सहस्रांशुर्महाभावुर्वीरबाहुर्महोदधिः समुद्रोद्धीरकूपारः पारावारः सरित्पतिः गोकुलानन्दकारी च प्रतिज्ञा परिपालकः समुद्रोद्दिरकूपारः पारावारः सरित्पतिः गोकुलानन्दकारी च प्रतिज्ञा परिपालकः सदा रामः कृपारामो महारामो धनुर्धरः पर्वतः पर्वताकारो गयो गेयो द्विजप्रियः सदा रामः कृपारामो महारामो धनुर्धरः पर्वतः पर्वताकारो गयो गेयो द्विजप्रियः कम्बलाश्वतरो रामो रामायण प्रवर्तकः द्वैर्दिवो दिवसो दिव्यो भव्यो भावी भयापहः कम्बलाश्वतरो रामो रामायण प्रवर्तक द्योर्दिवो दिवसो दिव्यो भव्यो भावि भयापः पार्वती भाग्य सहितो भ्राता लक्ष्मी विलासवान विलासी साहसी सर्वी गर्वी गर्वित लोचनः पार्वती भाग्य सहितो भ्राता लक्ष्मी विलासवान विलासी साहसी सर्वी गर्वी गर्वित लोचनः मुरालिर्लोक धर्मज्ञो जीवनो जीवनान्तकः
यमो याम दियोर्मनो यामी याम विधायकः मुरारिर्लोकधर्मज्ञो जीवनो जीवनात्मकः यमो यमादिर्यमनो यामी याम विधायकः वंसुली पांसुः पाण्डुर्जुन वल्लभः ललिता चंद्रिका माली मालाम्बुजाश्रयः वंसुली पांसु पाण्डुरर्जुन वल्लभः ललिता चंद्रिका माली मालाम्बुजाश्रयः अम्बुजाक्षो महायक्षो दक्षिश्चिन्तामणिः प्रभुः मणिर्दिनमणिश्चैव केदारो बदराश्रयः अम्बुजाक्षो महायक्षो दक्षिश्चिन्तामणिः प्रभु मणिर्दिनमणिश्चैव केदारो बदराश्रयः बदरीवन सम्प्रीतो व्यासः सत्यवती सुतः अमरारिर्निहन्ता च सुधा सिन्धुर्विधूतयः बदरीवन सम्प्रीतो व्यासः सत्यवती सुतः अमरारिनिहन्ता च सुधा सिन्धुर्विधूतयः चन्द्रो रविः शिवः शूली चक्री चैव गदाधरः श्रीकर्ता श्रीपतिः श्रीधः श्रीदेवो देवकी सुतः चन्द्रो रविः शिवः शूली चक्री चैव गदाधरः श्रीकर्ता श्रीपतिः श्रीधः श्रीदेवो देवकी सुतः श्रीपतिः पुण्डरीकाक्षः पद्मनाभो जगत्पतिः वासुदेवो प्रमेयात्मा केशवो गरुडध्वजः श्रीपतिः पुण्डरीकाक्षः पद्मनाभो जगत्पतिः वासुदेवो प्रमेयात्मा केशवो गरुडध्वजः नारायणः परं धाम देवदेवो महेश्वरः चक्रपाणिः कलापूर्णो वेदवेद्यो दयानिधिः नारायणः परं धाम देवदेवो महेश्वरः चक्रपाणि कलापूर्णो वेदवेद्यो दयानिधिः भगवान् सर्वभूतेषु गोपालः सर्वपालकः अनन्तो निर्गुणो अनन्तो निर्विकल्पो निरञ्जनः भगवान् सर्वभूतेषु गोपालः सर्वपालकः अनन्तो निर्गुणोऽनन्तो निर्विकल्पो निरञ्जनः निराधारो निराकारो निराभासो निराश्रयः पुरुषः प्रणवातीतो मुकुन्दः परमेश्वरः निराधारो निराकारो निराभासो निराश्रयः पुरुषः प्रणवातीतो मुकुन्दः परमेश्वरः फलावनिः सार्वभौमो वैकुण्ठो भक्तवत्सलः विष्णुर्दामोदरः कृष्णो माधवो मथुरापतिः श्रावणी सार्वभौमो वैकुण्ठो भक्तवत्सलः विष्णुर्दामोदर कृष्णो माधवो मथुरापतिः देवकी गर्भसम्भूतो यशोदावत्सलो हरिः शिवः सङ्कर्षणः शम्भुर्भूतनाथो दिवस्पतिः देवकी गर्भसम्भूतो यशोदावत्सलो हरि शिवः सङ्कर्षणः शम्भुर्भूतनाथो दिवस्पतिः अव्ययः सर्वधर्मज्ञो निर्मलो निरुपद्रवः निर्वाणनायको नित्यो नीलजीमूतसन्निभः अव्ययः सर्वधर्मज्ञो निर्मलो निरुपद्रवः निर्वाणनायको नित्यो नीलजीमूतसन्निभः कलाक्षयश्च सर्वज्ञः कमलारूपतत्परः ऋषिकेशः पीतवासो वसुदेव प्रियात्मजः कलाक्षयश्च सर्वज्ञ कमलारूपतत्परः ऋषिकेशः पीतवासो वसुदेव प्रियात्मजः नन्दगोपकुमारार्यो नवनीतासनः प्रभुः पुराणपुरुषः श्रेष्ठः शङ्खपाणिः सुविक्रमः नन्दगोपकुमारार्यो नवनीताशनः प्रभु पुराणपुरुषः श्रेष्ठः शङ्खपाणिः सुविक्रमः अनिरुद्धश्चक्ररथः सारङ्गपाणिश्चतुर्भुजः गदाधरः सुरार्तिघ्नो गोविन्दो नन्दकायुधः अनिरुद्धश्चक्ररथः शारङ्गपाणिश्चतुर्भुजः गदाधरः सुरार्तिघ्नो गोविन्दो नन्दकायुधः वृन्दावनचरः सौरिर्वेणुवाद्य विशारदः
तृणावर्तान्तको भीमो साहसो बहुविक्रमः वृन्दावनचरः शौरिर्वेणुवाद्यविशारदः तृणावर्तान्तको भीमो साहसो बहुविक्रमः सकटासुर संहारी बकासुर विनाशनः धेनुकासुर संघातः पूतनारिर्नृकेसरी शकटासुर संहारी बकासुर विनाशनः धेनुकासुर संघातः पूतनारिर्केसरी पितामहो गुरुः साक्षी प्रत्यगात्मा सदाशिवः अप्रमेयः प्रभु प्राज्ञो अप्रतर्क्यः स्वप्नवर्धनः पितामहो गुरुः साक्षी प्रत्यगात्मा सदाशिवः अप्रमेयः प्रभुः प्राज्ञो यः स्वप्नवर्धनः धन्यो मान्यो भवो भावो धीरः शान्तो जगद्गुरुः अन्तर्यामीश्वरो दिव्यो दैवज्ञो देवता गुरुः धन्यो मान्यो भवो भावो धीरः शान्तो जगद्गुरुः अन्तर्यामीश्वरो दिव्यो दैवज्ञो देवता गुरुः क्षीराब्धिशयनो धाता लक्ष्मीवान् लक्ष्मणाग्रजः धात्रीपतिरमेयात्मा चन्द्रशेखर पूजितः क्षीराब्धिशयनो धाता लक्ष्मीवान् लक्ष्मणाग्रजः धात्रीपतिरमेयात्मा चंद्रशेखर पूजितः लोक साक्षी जगच्चक्षुः पुण्यचारित्र कीर्तनः कोटि मनमथ सौंदर्यो जगन्मोहन विग्रह लोक साक्षी जगच्चक्षुः पुण्यचारित्र कीर्तनः कोटि मनमथ सौंदर्यो जगन्मोहन विग्रह मंदस्मित तमो गोपो गोपिका परिवेष्टितः फुल्लारविंद नयनस् चाणूरान्द्र निषूदनः मंदस्मित तमो गोपो गोपिका परिवेष्टितः फुल्लारविंद नयनश्च चाणूरान्द्र निषूदनः इंद्रीवरदलस्यामो बर्हिवर्हावतंसकः मुरलीनिनदाह्लादो दिव्यमाला माल्यांबराश्रयः इंद्रीवरदलश्यामो बर्हिवर्हावतंसकः मुरलीननदाह्लादो दिव्यमाल्याम्बराश्रयः सुकुपोलयुगः शुभ्रू युगलः सुललाटकः कम्बुग्रीवो विशालाक्षो लक्ष्मीवान् शुभलक्षणः सुकपोलयुगः शुभ्रो युगलः सुललाटकः कम्बुग्रीवो विशालाक्षो लक्ष्मीवान् शुभलक्षणः पीनवक्षाश्चतुर्बाहुश्चतुर्मूर्तिस्त्रिविक्रमः कलङ्करहितः शुद्धो दुष्टशत्रुनिबर्हणः पीनवक्षाश्चतुर्बाहुश्चतुर्मूर्तिस्त्रिविक्रमः कलङ्करहितः शुद्धो दुष्टशत्रुनिबर्हणः किरीटकुण्डलधरः कटकाङ्गदमण्डितः मुद्रिकाभरणोपेतः कटिसूत्रविराजितः किरीटकुण्डलधरः कटकाङ्गदमण्डितः मुद्रिकाभरणोपेतः कटिसूत्रविराजितः मञ्जीररञ्जितपदः सर्वाभरणभूषितः विन्यस्तपादयुगलो दिव्यमङ्गलविग्रहः मञ्जीररञ्जितपदः सर्वाभरणभूषितः विन्यस्तपादयुगलो दिव्यमङ्गलविग्रहः गोपिकानयनानन्दः पूर्णश्चन्द्रनिभाननः समस्तजगदानन्दः सुन्दरो लोकनन्दनः गोपिकानयनानन्दः पूर्णश्चन्द्रनिभाननः समस्तजगदानन्दः सुन्दरो लोकनन्दनः यमुनातीरसञ्चारी राधामनमथ वैभवः गोपनारी प्रियो दान्तो गोपी वस्त्रापहारकः यमुनातीरसञ्चारी राधामनमथ वैभवः गोपनारी प्रियो दान्तो गोपी वस्त्रापहारकः शृङ्गारमूर्तिः श्रीधामा तारको मूलकारणं षष्टिसंरक्षणोपायः क्रूरासुरविभञ्जनः शृङ्गारमूर्तिः श्रीधामा तारको मूलकारणं सृष्टि संरक्षणोपायः क्रूरासुरविभञ्जनः नरकासुरहारी च मुरारिर्वैरिमर्दनः आदितेय प्रियो दैत्य भीकरश्चेन्दुशेखरः नरकासुरहारी च मुरारिर्वैरिमर्दनः आदितेय प्रियो दैत्य
भीकरश्चेन्दुशेखरः जरासंध कुलध्वंसी कंसारातिः सुविक्रमः पुण्यश्लोकः कीर्तनीयो यादवेन्द्रो जगन्नुतः जरासन्धकुलध्वंसी कंसारातिः सुविक्रमः पुण्यश्लोकः कीर्तनीयो यादवेन्द्रो जगन्नुतः रुक्मिणी रमणः सत्य भामा जाम्बवती प्रियः मित्रविन्दानाग्निजिते लक्ष्मणा समुपासितः रुक्मिणी रमणः सत्य भामा जाम्बवती प्रियः मित्रविन्दानाग्निजिति लक्ष्मणा समुपासितः सुधाकर कुले जातो अनंत प्रबल विक्रमः सर्वसौभाग्य संपन्नो द्वारिकायामुपस्थितः सुधाकर कुले जातो अनंत प्रबल विक्रमः सर्व सौभाग्य संपन्नो द्वारकायामुपस्थितः भद्रासूर्यसुतानाथो लीला मानुष विग्रह सहस्र षोडश स्त्रीषु भोगमोक्षैकदायकः भद्रासूर्यसुतानाथो लीला मानुष विग्रह सहस्र षोडश स्त्रीशो भोगमोक्षैकदायकः वेदांत वेद्यः संवेद्यो वैद्य ब्रह्मांड नायकः गोवर्धनधरो नाथः सर्वजीव दयापरः वेदांत वेद्यः संवेद्यो वैद्य ब्रह्मांड नायकः गोवर्धनधरो नाथः सर्वजीव दयापरः मूर्तिमान् सर्वभूतात्मा आर्तत्राणपरायणः सर्वज्ञः सर्वसुलभः सर्वशास्त्र विशारदः मूर्तिमान् सर्वसम्भूतात्मा आर्तत्राणपरायणः सर्वज्ञः सर्वसुलभः सर्वशास्त्र विशारदः गुणैश्वर्य संपन्नः पूर्णकामो धुरन्धरः महानुभावः कैवल्य दायको लोकनायकः षड्गुणैश्वर्य संपन्नः पूर्णकामो धुरन्धरः महानुभावः कैवल्य दायको लोकनायकः आदिमध्यांतरहितः शुद्ध सात्विक विग्रह असमानः समस्तात्मा शरणागत वत्सलः आदिमध्यांतरहितः शुद्ध सात्विक विग्रह असमानः समस्तात्मा शरणागत वत्सलः उत्पत्ति स्थिति संहार कारणं सर्व कारणं गंभीरः सर्वभावज्ञः सच्चिदानंद विग्रह उत्पत्ति स्थिति संहार कारणं सर्व कारणं गंभीरः सर्वभावज्ञः सच्चिदानंद विग्रह विश्वक्सेनः सत्यसन्धः सत्यवान् सत्यविक्रमः सत्यव्रतः सत्यसंज्ञः सर्वधर्मपरायणः विश्वक्सेनः सत्यसन्धः सत्यवान् सत्यविक्रमः सत्यव्रतः सत्यसंज्ञः सर्वधर्मपरायणः आपन्नार्ति प्रशमनो द्रौपदी मानरक्षकः कंदर्पजनकः प्राज्ञो जगन्नाटक वैभवः आपन्नारति प्रशमनो द्रौपदी मानरक्षकः कंदर्पजनकः प्राज्ञो जगन्नाटक वैभवः भक्तिवस्यो गुणातीतः सर्वैश्वर्य प्रदायकः दमघोष सुतद्वेषी बाणबाहु विखण्डनः भक्तिवश्यो गुणातीतः सर्वैश्वर्य प्रदायकः दमघोष सुतद्वेषी बाणबाहु विखण्डनः भीष्म भक्ति प्रदो दिव्यः कौरवान्वयनाशनः कौन्तेय प्रिय बन्धुश्च पार्थस्यन्दन सारथिः भीष्म भक्ति प्रदो दिव्यः कौरवान्वयनाशनः कौन्तेय प्रिय बन्धुश्च पार्थस्यन्दन सारथी नारसिंहो महावीरः स्तम्भजातो महाबलः प्रह्लाद वरदः सत्यो देवपूज्यो भयङ्करः नारसिंहो महावीरः स्तम्भजातो महाबलः प्रह्लाद वरदः सत्यो देवपूज्यो भयङ्करः उपेन्द्र इन्द्रावरजो वामनो बलिबन्धनः गजेन्द्र वरदः स्वामी सर्वदेव नमस्कृतः उपेन्द्र इन्द्रावरजो वामनो बलिबन्धनः गजेन्द्र वरदः स्वामी
सर्वदेव नमस्कृतः शेष पर्यंक शयनो वैनतेय रथो जयी अव्याहत बलैश्वर्य संपन्नः पूर्णमानसः शेष पर्यंक शयनो वैनतेय रथो जयी अव्याहत बलैश्वर्य संपन्नः पूर्णमानसः योगेश्वरेश्वरः साक्षी क्षेत्रज्ञो ज्ञानदायकः योगिः पंकजावासो योगमाया समन्वितः योगेश्वरेश्वरः साक्षी क्षेत्रज्ञो ज्ञानदायकः योगी हृत पंकजावासो योगमाया समन्वितः नाद बिंदु कलातीतस् चतुर्वर्ग फलप्रदः सुष्मणा मार्ग संचारी देहस्यांतर संस्थितः नाद बिंदु कलातीतः चतुर्वर्ग फलप्रदः सुषुम्ना मार्ग संचारी देहस्यांतर संस्थितः देहेन्द्रियमनः प्राण साक्षी चेतः प्रसादकः सूक्ष्मः सर्वगतो देही ज्ञान दर्पण गोचरः देहेन्द्रिय मनः प्राण साक्षी चेतः प्रसादकः सूक्ष्मः सर्वगतो देहि ज्ञान दर्पण गोचरः तत्त्वत्रयात्मको व्यक्तः कुण्डली समुपाश्रितः ब्रह्मण्यः सर्वधर्मज्ञः शान्तो दान्तो गतक्लमः तत्त्वत्रयात्मको व्यक्तः कुण्डली समुपाश्रितः ब्रह्मण्यः सर्वधर्मज्ञः शान्तो दान्तो गतक्लमः श्रीनिवासः सदानन्दो विश्वमूर्तिर्महाप्रभुः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् श्रीनिवासः सदानन्दो विश्वमूर्तिर्महाप्रभु सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् समस्त भुवनाधारः समस्त प्राणरक्षकः समस्त सर्वभावज्ञो गोपिका प्राणवल्लभः समस्त भुवनाधारः समस्त प्राणरक्षकः समस्त सर्वभावज्ञो गोपिका प्राणवल्लभः नित्योत्सवो नित्यसौख्यो नित्यश्रीर्नित्यमङ्गलः व्यूहार्चितो जगन्नाथः श्रीवैकुण्ठपुराधिपः नित्योत्सवो नित्यसौख्यो नित्यश्रीर्नित्यमङ्गलः व्यूहार्चितो जगन्नाथः श्रीवैकुण्ठपुराधिपः पूर्णानंद घनीभूतो गोपवेशधरो हरिः कलापकुसुम श्यामः कोमलः शांत विग्रह पूर्णानंद घनीभूतो गोपवेशधरो हरिः कलापकुसुम श्यामः कोमलः शांत विग्रह गोपांगनावृतो अनंतो वृंदावन समाश्रयः वेणुवादरतः श्रेष्ठो देवानां हितकारकः गोपांगनामृतो नंतो वृंदावन समाश्रयः वेणुवादरतः श्रेष्ठो देवानां हितकारकः बालक्रीडा समासक्तो नवनीतस्य तस्करः गोपालकामिनी जारस चोर जार शिखामणिः बालक्रीडा समासक्तो नवनीतस्य तस्करः गोपालकामिनी जारश् चोरजार शिखामणिः परज्योतिः पराकाशः परावासः परिस्फुटः अष्टादशाक्षरो मन्त्रो व्यापको लोकपावनः परज्योतिः पराकाशः परावासः परिस्फुटः अष्टादशाक्षरो मन्त्रो व्यापको लोकपावनः सप्तकोटि महामंत्र शेखरो देव शेखरः विज्ञान ज्ञान संधानस तेजो राशिर जगत्पतिः सप्तकोटि महामंत्र शेखरो देव शेखरः विज्ञान ज्ञान संधानस तेजो राशिर्जगत्पतिः भक्तलोक प्रसन्नात्मा भक्त मंदार विग्रह भक्त दारिद्र दमनो भक्तानां प्रीतिदायकः भक्तलोक प्रसन्नात्मा भक्त मंदार विग्रह भक्त दारिद्र्य दमनो भक्तानां प्रीतिदायकः भक्ताधीन मनाः पूज्यो भक्तलोक शिवंकरः भक्ताभीष्ट प्रदः सर्व भक्ताघौघ निकृन्तनः भक्ताधीन मनः पूज्यो भक्तलोक शिवंकरः भक्ताभीष्ट प्रदः सर्व भक्ताघौघ निकृन्तनः
कीर्तनः अपार करुणा सिंधुर भगवान भक्त तत्परः अपार करुणा सिंधुर भगवान भक्त तत्परः अपार करुणा सिंधुर भगवान भक्त तत्परः अपार करुणा सिंधुर भगवान भक्त तत्परः। जय जय श्री सम्मोहन तंत्रे पार्वतीश्वर संवादे श्री गोपाल सहस्रनाम स्तोत्रम। जय जय श्री श्रीहरिवंश